अहसूते सव्यं तव नयनम् अर्कात्मकतया त्रियामां वामं ते सृजति रजनी नायकतया तृतीया ते दृष्टिः दरदलित हेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोः अन्तरचरी विशाला कल्याणी स्फुटरुचिः अयोध्या कुवलयैः कृपाधारा धारा किमपि मधुरा आभोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तबकमकरन्दैकरसिकं कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सखी शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखीषु स्मेरा ते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुराम्भेत्तुः चित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपति कुलोत्तं सकलिके तव आकर्णाकृष्ट स्मरशरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रत्रितयमिदम् ईशानदयिते पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रान् उपरतान् रजसत्वं बिभ्रत्तम इति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः नदशोणो गङ्गा तपनतनयेति ध्रुवममुं त्रयाणां तीर्थानाम् उपनयसि सम्भेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता
నిలీయంతే తోయే నియతమనిమేషా శఫరికాః ఇయం చ శ్రీర్బద్ధచ్ఛదపుటకవాటం కువలయం జహాది ప్రత్యూషే నిశిచ విఘటయ్య ప్రవిశతి దృశాద్రాఘీయస్య దరదళితనీలోత్పలరుచా దవీయాంసం దీనం స్నపయ కృపయా మామపి శివే అనేనాయం ధన్యో భవతి న చ తే హానిరియత వనేవ హర్మ్యేవ సమకర నిపాతో హిమకరః. ఓం శ్రీ మహాలక్ష్మ్యై నమః, శ్రీ మహాకాళ్యై నమః, శ్రీ మహాసరస్వత్యై నమః. సర్వం శ్రీ మహాదేవ్యాః చరణారవిందార్పణమస్తు. ఓం తత్సత్.